ओम श्री गुरुभ्यो नमः। हरि ओम। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपवस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद नः शृण्वन्नोतिभिश्यै जसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभिद्रियवतु। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। सदाशिवसमारम्भा शङ्कराचार्यमध्यमा अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्पराम्। ओम गणनाथ सरस्वती रवि शुक्र बृहस्पति पंचैतां संस्मरे नित्यं वेदवाणीं प्रवर्तये। ओम अथर्ववेदस्य रम्यं गृहं सूक्तम्। ओम ऊर्जं बिभ्रत वसुवनीषु मेधा अघोरेण चक्षुषा मित्रियेण गृहानेमिषु मना वन्दमानोरमध्वं मा विभीतमद् इमे गृहामयो भुव ऊर्जस्वन्दवयस्वन्तः पूर्णावामेन तिष्ठन्तस्तेनो जानन्त्वा यतः येषा मध्येति प्रवसन् येषु सौमनसो बभूः गृहानुबह्वयामहे तेनो जानन्त्वा यतः उपहूता भूरि धनाः सखाय स्वादुसम्मुदः अक्षुध्या अतृष्यास्त आगृहामास्मुत विवीतना उपहूता इह गाव उपहूता अजावयः अथो अन्नस्य कीलाल उपहूतो गृहेषु नः सूनृतावन्तः सुभगा इरावन्तो हसामुदाः अदृश्या अक्षुध्यास्त आगृहामास्मद् बिभीतना इहैव स्तमानुगात विश्वारूपाणि पुष्यत ऐष्यामि भद्रेण सह भूयांसो भवता मया अथ अथर्ववेदस्य तपः सूक्तम्। ओम तदग्ने तपसा उपतप्यामहे तपः प्रिया श्रुतस्य भूयास्मायुष्मन्तः सुमेधसः अग्ने उपस्तप्यामः उपतप्यामहे तपः श्रुतानि शृण्वन्तो वयमायुष्मन्तः सुमेधसः अथ अथर्ववेदस्य शत्रुनाशनं सूक्तम्। ओम अयमग्निः सत्पतिर्वृद्धवृष्णोरथीव पत्ति जानयत पुरोहितः नाभा पृथिव्यां निहितो दविद्युदधस्पदं कृणुता ये प्रोदन्यवः ऋतनाजितं सहवानमग्ने मुक्थैर्हवामहे परमात्सदस्थाद् स नः पर्षददिद्दुर्गाणि विश्वाक्ष्यामद्देवोति दुरितान्यग्निः अथ अथर्ववेदस्य पापमोचनं सूक्तम्। ओम इदं यद कृष्णस्य गुणीरभिनिष्पदन्नपि पतद्
आपो मा तस्मात् सर्वस्मादुरितात् पान् त्वं हसः इदं यद् कृष्णस्य गुणीरवां वृक्षन्निरृते ते मुखेन अग्निर्मा तस्मादेन सोगार्ह पत्यः प्रमुञ्चतु अथ अथर्ववेदस्य दुरितनाशनं सूक्तम् ॐ प्रतीचीनाफलो हि त्वमपामार्गरुरोहिथ सर्वान् मत्स्यवधां अधिवरीयो यावया इतः यदुष्कृतं यच्छमालं यद्वाचेरिमपापया त्वया तदविश्वतो मुखपामार्गापमृज्महे श्यावदता कुनखिना वंडे नयत्सहासिमा अपामार्गत्वया वयं सर्वं तदपामृज्महे। हरिः ओम्।